टीकाकारं वररुचिं भाष्यकारं पतंजलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सत्यं सृष्टेरारम्भादेव यथा व्याकरणस्य परंपरा प्रवहमाना आसीत् इदानीमपि प्रवहते। तत्र श्रुतिरपि प्रमाणं। ब्रह्मा बृहस्पतये प्रोवाच, बृहस्पति इंद्राय, इंद्रो भरद्वाजाय, भरद्वाज ऋषिभ्यः, ऋषयो ब्राह्मणेभ्यः इति। एतञ्च श्रेष्ठे आरंभादेव व्याकरण शास्त्रस्यापि परंपरा प्रवहमाना दृश्यते। सत्सु अनेकेषु व्याकरणेषु पाणिनि व्याकरणस्य महत्वं सर्वथा सर्वातिशयी वरीवर्ति। तत्र कारणं कानिचित् व्याकरणानि वेद शब्द साधकान्येव, कानिचित् च लोक शब्द साधकान्येव। परंच इदं हि पाणिनीयं व्याकरणं लोक वेद उभय शब्द साधकम्। अतः अस्य वैशिष्ट्यं वर्तते। अस्याः अष्टाध्याय्याः संरचनायाः वैशिष्ट्यं यदि उत्पादयामि चेत् मम तु वैज्ञानिकत्वं साधनीयम् अस्ति। मान्याः विज्ञानं न केवलं तंत्र प्रयोगस्य ज्ञानं, विज्ञानं न केवलं मैकेनिक इत्यादिकम् इदानीं कारयन्त्राणाम् अन्य यन्त्राणां निर्माणं तस्य विशेष ज्ञानं। विज्ञानं नाम आध्यात्मिकं ज्ञानं, ब्रह्म विषयकं ज्ञानं, सृष्टेरारम्भस्य चिन्तन ज्ञानं, प्रकृतेर्ज्ञानं, शब्द ब्रह्मणः ज्ञानमपि वर्तते। तत्रैव पाणिनिना अष्टाध्याय्यं शब्द ब्रह्म विषयकं यादृशः विचारः प्रस्तुतः अस्ति तद्विषये ईषद् वक्तुम् अहं समुत्से। मान्याः माहेश्वर सूत्राणि आधारीकृत्य एषा अष्टाध्यायी प्रवर्तमाना वर्तते। इमानि माहेश्वर सूत्राणि न पाणिनि विरचितानि, अत्र संदेहः नास्ति। यतो हि आदौ लिखितानि एतानि माहेश्वर सूत्राणि इति। माहेश्वराणि इत्यस्य महेश्वर प्रसादात् लब्धानि इति लघुशब्देन्दुशेखरे प्रतिपादितं वर्तते। एतेन सुस्पष्टं जायते यत् माहेश्वर सूत्राणि पाणिनि प्रणीतानि न सन्ति, अपितु पाणिनि व्याकरणस्य अष्टाध्याय्याः तत्र श्रोतभूतानि वर्तन्ते। तथापि बहुविचारः कृतः अस्ति। माहेश्वर सूत्रेषु अ इ ऊर्ण इत्यादिषु संधि कथन न कृतः। यथा च लोके उपेन्द्र इत्यादौ उपधनम् इंद्र इत्यत्र संधिर्विधीयते, आदिमे एव सूत्रे संधिरहितः प्रयोगः कथमिति। तत्र अनेकानि समाधानानि ग्रंथकारैः प्रदत्तानि। एकस्तु अनुकरणत्वात्, यथा शिवढक्कातः शब्दः ध्वनिर्वा श्रुतः तथैव तेन लिखितः, अतः अत्र संधेः आवश्यकता नास्ति अनुकरणत्वादिति। अपरं तत्र समाधानं दत्तं श्रुतिवत् एतदस्ति। सूत्रम् अस्ति, छन्दोवत् सूत्राणि भवन्ति, छन्दसदृष्टानुविदित्वात् तत्र किमपि कर्तुं न शक्यते। यथा श्रुतिः अविकला भवति तथैव श्रुतित्वात् इमानि सूत्राणि अविकलानि वर्तन्ते इति। अन्यदपि तत्र समाधानं दत्तम् अस्ति। अ इ उ निपाताः वर्तन्ते, चादयो असत्वे इति सूत्रेण निपात संज्ञकत्वात् निपात एकाजनम् इत्यनेन प्रकृतिवद् भावो भवति, अतः अत्र संधिर्नास्ति इति समाधानं दत्तम्। एवमेव वृद्धिरादेश इति सूत्रे कियान् विचारः कृतो वर्तते, तद्विषये यदि वयं चिन्तयामः तदा महत् आश्चर्यम् अस्माभिः अनुभूयते। अत्र प्रथमः विचारः आगतः, इदं सूत्रं द्विपदात्मकं त्रिपदात्मकं वा इति। यदि द्विपदात्मकम् अस्ति चेत् तदा आदैच इत्यत्र कः समासः। यदि द्वन्द्वः समासः स्वीक्रियते चेत् तदा को द्वन्द्वः। इतरेतर द्वन्द्वः स्वीक्रियते चेत् तदा द्विवचनं नेन भाव्यम्। यदि समाहार द्वन्द्वः स्वीक्रियते चेत् तदा चवर्गान्तत्वात् द्वन्द्वात् चोदशहान्तात् समाहारे इति सूत्रेण समासात् विधे प्रसक्तिः कुतो न इति। अतः एतत् सर्वम् अत्र समाहितम् अपि वर्तते। तत्र नागेश भट्टः ब्रूते नात्र समासः, तत्रापि कारणं यत् कर्मधारय योग्य पदानां समासाभावस्य सूत्रकारस्य शैली सिद्धत्वादिति। पुनश्च तत्र विचारः क्रियते यत् आदैच इत्यत्र तप्रकरणस्य किं प्रयोजनं। स्पष्टार्थम् उत आकारस्य दीर्घमात्र समकाल बोधनार्थम्
उत वा ऐच इत्यत्रापि दीर्घं कालस्य बोधनार्थम् उत केवल ऐजार्थं वर्तते इति एतत् सर्वम् अत्र विचारः कृतो वर्तते। पुनश्च तत्र विचारः क्रियते यद् वृद्धिरादिति वृद्धिसूत्रं संज्ञासूत्रम् आदेशः आगमो वा इति। यदि संज्ञासूत्रं स्वीक्रियते चेत् तदा वृद्धि संज्ञा आदेश वा संज्ञा कथं ज्ञायते वृद्धिरेव संज्ञा नादेश संज्ञा इति विचारः। एवं च आदेश कथं न स्वीक्रियते कथं न आगम स्वीक्रियते इति अनेक विधं तत्र समाधानम् अपि प्रदत्तं वर्तते। यदि अत्र आदेश पदेन वर्णत्रयं गृह्यते आकार इकार उकाराः तत्र तद्भावितास्ते वर्णाः आकार इकार उकाराः वा गृह्यन्ते उत अतद्भाविताः अपि त्रयः वर्णाः गृह्यन्ते। यदि तद्भाविताः गृह्यन्ते चेत् तदा कः दोषः। यदि अतद्भावितास्ते आकार इकार उकाराः गृह्यन्ते तदा कः दोषः। उभय स्वीकार्य कः लाभः अन्यतर स्वीकार्य कः लाभः। एतादृशः महान् विचारः एकस्मिन् द्विपदात्मके सूत्रे कृतो वर्तते। एकैकस्य प्रश्नस्य समाधानं भाष्यकारेण दत्तम्। पाणिनिं प्रति कियान् श्रद्धा भाष्यकारस्य आसीत् तदपि द्रष्टुं शक्यते यत् सामर्थ्ययोगा नहि किञ्चित् अत्र पश्यामि शास्त्रे यदनर्थकं स्यादिति। अत्र वर्णेनाप्यनर्थकेन न भवितव्यं किं पुनरेयता सूत्रेण इति तत्र अशक्यम्। अतः भाष्यकारेण पाणिनि अष्टाध्याय्यः एकैकस्य सूत्रस्य एकैकं सूत्रम् आधाय सूत्रस्थम् एकैकं पदम् आधाय यादृशं विस्तृतं व्याख्यानं शास्त्रेषु प्रतिपादितं तदेव पाणिनीय सूत्रस्य वैज्ञानिकत्वं साधयति। अहम् एकैकं पक्षम् आधाय ईषद् स्थालीपुलकन्यायेन इदानीं प्रस्तोमीति। तत्र प्रथमः पक्षः आसीत् द्विपदात्मकं वा इति। यदि द्विपदात्मकं श्रूयते स्वीक्रियते चेत् तदा वृद्धि इत्येकं पदम् आदेश इति द्वितीयं पदम्। आदेश इत्यत्र द्वन्द्व समासः अस्ति समाहार द्वन्द्व अस्ति। समाहार द्वन्द्वस्य तत्र सन्नपुंसकम् इत्यनेन नपुंसकत्वात् सोमोर् नपुंसकादिति सूत्रेण सुपोर् लुक् सत्यपि अत्र समासान्त विधिर्नास्ति यतो हि परिभाषा वर्तते समासान्त विधिरनित्य इति। नागेश भट्ट समादधाति पदत्रयं वर्तते वृद्धि पृथक् पदम् आदेश इति पृथक् पदम् आतिचि पृथक् पदम् ऐच इति पृथक् पदम्। यदि समास एव न स्वीक्रियते तदा समाहार द्वन्द्वस्य कथैव नोदेति। यदि समाहार द्वन्द्वः नास्ति चेत् तदा समासान्त विधेयस्य प्रसंग एव नोदेति। अतः हलन्त्यम् इत्यत्रापि सूत्रे नागेश भट्टेन उक्तं यत् समासः नास्ति हल अन्त्यम हलन्त्यमिति अस्ति समाधानम्। इत्थञ्च पुनस्तत्र चर्चा क्रियते तपर्करण विषये। कश्चित् ब्रूते आत् इत्यत्र तपर्करणेन आकारस्य बोधः नास्ति केवलं तत्र संदेह निवारणार्थम् अस्ति। यदि तत्र तपर्करणं न क्रियेत तदा आ ऐच इत्यत्र वृद्धि भूत्वा ऐच इति। तदा कदाचित् संदेहः स्यात् ऐच इत्यत्र वर्णद्वयं वर्णत्रयं वा इति। अतः स्पष्टार्थं तपरग्रहणं कृतमस्ति। तत्र समाधानं दत्तं यत् स्पष्टार्थं प्रयत्न विशेषः न कार्य व्याख्यानतो विशेष प्रतिपत्तिर्नहि संदेहाद लक्षणमिति। सर्वत्र व्याख्यानेनैव अस्माभिः तत्र समाधानं क्रियते। यथा च अयुण् इत्यादि सूत्रेषु लण् इत्यादि सूत्रेषु णकारद्वयस्य उपस्थिते अण् इत्यत्र संदेहे जाते व्याख्यानाद् अस्माभिर्गृह्यत। सर्वत्र पूर्वेण न गृह्यते सर्वत्र परेणेन गृह्यते ऋतेनुदित सवर्णस्य इति एतत् सूत्रं परिहाय इति। तस्मिन् सूत्रे अण् इति परेणापि गृह्यते। तथैव व्याख्यास्यामः ऐच इत्यत्र आकार प्रतिष्ठा वर्तते तेन ऐच इत्यनेनैव आकारस्य ऐकारस्य औकारस्य त्रयाणामपि वर्णानां बोधः अस्ति। अतः स्पष्टार्थं नादीति। यदि तपर्करणस्य प्रयोजनं तः परो यस्मात् इति विग्रहः बहुब्रीहि स्वीक्रियते चेत् तदा तकारः आकारात् परः उपदिष्टः वर्तते तेन तपरस्य संगति आकारे गच्छति। अतः तपर्करणस्य तत्र सवर्ण ग्रहणार्थमिति। यदि तपरग्रहणं न क्रियते तदा दीर्घस्य बोधस्तु स्यादेव परञ्च दीर्घे उदात्त अनुदात्त स्वरिताः ये स्वराः सन्ति तेषां ग्रहणं भवितुं नार्हति। तपरकरण लाभात् सवर्ण ग्रहणाच्च उदात्तादीनामपि ग्रहणं भवितुम् अर्हति।
भाष्यकारः पुनः वदति स्वरभेदत्वात् यत् भवता उच्यते कथं न तत्र गुणभेदात् इत्युच्यते इति। यतो हि अनुनासिकं हि येषाम् अधिको गुणः इति भाष्यकारेण उक्तः वर्तते। अतः यथा स्वरस्य भेदः लोके दृश्यते अतएव उदात्ते उच्चारिते अनुदात्तं यः शिष्यः उच्चार्येत् तस्मै खण्डिकोपाध्याय शिष्याय चपेटां ददाति इति। स्वरभेदः यथा लोके दृश्यते तथैव गुणभेदोऽपि दृश्यते एव। तत् यथा तत्र समाधानं दत्तम् अस्ति। गुणः अभेदका भवन्ति एकः पक्षः, गुणः भेदका इति अपरो पक्षः। परञ्च यथा गुणः भेदका इत्यत्र उदाहरणम् एकोऽयम् आत्मा उदकं नाम तदिदं शीतलं तदिदम् उष्णम् इति। एतेन ज्ञायते गुणः भेदकाः इति। पुनश्च गुणः अभेदका इत्यपि समाधानं दत्तम् अस्ति। एक एव देवदत्त जत्यपि मुञ्चपि भवति स स्वकीयाम् आख्यां देवदत्त न जहाति एतेन ज्ञायते यत् अभेदका इति। पुनश्च प्रश्न आगच्छति यत् भेदका अभेदका सूत्रेषु उभयम् उक्तं वर्तते सिद्धांत पक्षः का इति। तत्र सिद्धांत पक्षे अभेदका गुण इति तत्र समाहितं वर्तते। एवं च एकस्मिन् सूत्रे कियान् विचारः दृष्टो वर्तते। एवं च तद्भावितानाम् अतद्भावितानां विषये यदि विचारः क्रियते चेत् तदा पुनः जिज्ञासा उदेति के तद्भाविता इति। तत्र समाधानं दत्तं यद् वर्धिरेचीति सूत्रेण अतुबधाया इति सूत्रेण एवं च किति च इति सूत्रेण तद्धिते स्वचमाद्य इत्यादिभिर्सूत्रे यः आकारः ऐकारः औकारो वा भाव्यन्ते ते तद्भाविताः सन्ति। यथा हि एकदनम् एक इत्यत्र एकैकम् इत्यत्र यो हि आकारो अस्माभिः कारितः ऐकारो यः कारितः स तद्भावितः। एवं गंगौघ इत्यत्र आकार उकार एतयोर द्वयोर वर्णयोर स्थाने यो हि औकारो कारितः भावितः स तद्भावितः उच्यते इति। परञ्च यदि सर्वत्र तद्भावितः एव गृह्यन्ते चेत् तदा शाला माला इत्यादिषु पूर्वतः स्वाभाविके रूपेण विद्यमानो यो हि आकारः स तु वृद्धि संज्ञायां न आगमिष्यति। एवं च तत्र क्लेशः स्यात्। यतो हि शालायां भव इत्यर्थे शालीया वृद्धा छ इति वृद्धलक्षणात् छ विधीयते स भवितुं नार्हति। अतः यथा अतद्भाविता गृह्यन्ते तथैव अतद्भावितारपि गृह्येरन्निति तत्र समाहितं वर्तते। किंच यदि अतद्भाविता न गृह्यन्ते चेत् तत्र सर्वभाषा इत्यत्र दीप्ति धातु यः अच प्रत्ययः कृतः अस्ति तेन अच प्रत्यय निमित्तेन तत्र वृद्धिर्नास्ति स्वतः एव आकारः अस्ति तद्भाविता अस्ति। अतः उत्तर पद वृद्धौ सर्वं च इति सूत्रेण अत्र उदात्त स्वरं प्राप्नोति। यद्यपि भाष्यकारेण तत्र समाधानद्वयं दत्तम् अस्ति। समास भेदेन विग्रह भेदेन तत्र दोषः परिहृतः अस्ति वर्तते। एवं च तावती भार्या यत्र तावत् भार्या इत्यत्रापि पुंवद्भावस्य प्रसक्तिः यावती भार्या इत्यत्रापि पुंवद्भावस्य प्रसक्तिः। भाष्यकारेण एतेषां सर्वेषां समाधानं तत्र व्याहृतं वर्तते। मदीयम् एतदपि उद्देश्यम् अस्ति। केचन जनाः वदन्ति ये पारम्परिकाः विद्वांसः भवन्ति तेषां ये अष्टाध्यायी ये अधीता भवन्ति भाषणे क्लेशः भवति अतएव पाणिनीय व्याकरणं त्याज्यम्। भाषणे क्लेशः भवति भाषा निरोद्धुं शक्यते। भवन्तः मां शृण्वन्ति पाणिनीय व्याकरणं मया अधीतं भाषणे क्लेशः नानुभूयते इति। अतः अयम् आक्षेपः अस्ति यत् पाणिनीय व्याकरणं येन अधीतं भवत्येन भाषणे क्लेशः भवति इति। तथैव प्रतिभाति यथा असक्तास्तत्पदं गन्तुं ततो निन्दां प्रकुर्वते इति। यो हि पाणिनीय व्याकरणं नाधीते न वा जानाति स आक्षेपं करोति। पाणिनीय व्याकरणं क्लिष्टं दुष्टं वर्तते। पाणिनीय व्याकरण इदानीं यत् संस्कृतस्य संस्कृतत्वं संस्कृतस्य यत् गाम्भीर्यं संस्कृतस्य यत् प्राञ्जलत्वं साधितं तत् इदानीमपि जीवत्येव अयावत् सृष्टिर्भविष्यति। यथा धाता पूर्वमकल्पयत् तथैव इदानीं तिष्ठति। यथा सृष्टि प्रारंभ काले संस्कृतं सुपरिष्कृतम् आसीत् तथैव इदानीं संस्कृतं सुपरिष्कृतं दृश्यते। तत्र पाणिनेः अष्टाध्याय्याः एव प्रभावः अस्ति। अहम् अत्र विरमामि। धन्यवादः।